अद्य श्रीब्रह्मणो द्वितीये व्रहते श्रीश्वेतवाराहकल्पे सप्तमे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे जम्बूद्वीपे भूर्लोके भारतवर्षे भरतखण्डे आर्याभर्तेकदेशान्तर्गतसौराष्ट्रप्रदेशे गोमत्याः पश्चिमदिग्भे अमरेलीमण्डलान्तर्गत तथास्तु विद्यापीठप्राङ्गणे प्रेममण्डिलसमीपे यज्ञमण्डपस्थिते द्विसहस्र एकाशीति एवम् एवं एकोनविंशतिचत्वारिंशततमे सप्तचत्वारिंशतिप्रभुवादिषष्ठीसंवत्सराणां मध्ये वर्तमाने सिद्धार्थनाम्नि संवत्सरे श्रीरवे उत्तरायणे वर्षाऋतौ महामाङ्गल्यफलप्रदमासोत्तमे मासे आषाढ़सेषपक्षे द्वाद्यांतिधाधिश्रेष्ठ अदय भौमवासरे शुभ काश्यपगोत्रोत्पन्न मेहमदाबाद शुभस्थन श्रीमान हितभाई महेश भाई भट्ट तस् शुब विदेश गमन शुभविदेशगमनयात्रा सुचारुवृत्या भवेत् इति शुभमनोकामनया बिभिर्ब्राह्मणैः वा ऋषिकुमारैः सहायेन मिलित्वा नित्य वैष्णदेवकर्म तथा च श्रीमद्भागवतमहापुराणस्य कोपि एकध्यायस्य यागाख्यं करमाहं करिष्ये